सप्तनवतितमं दशकम् त्रैगुण्याद् भिन्नरूपं भवति हि ही भुवने हीनमध्योत्तमयत् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः त्वक्षेत्रत्वन्निषेवादितु यदिह पुनस्त्वत्परं तत्तु सर्वम् प्राहुर्नैर्गुण्यनिष्ठम् तदनुभजनतो मङ्क्षुसिद्धो भवेयम् त्वय्येवन्यस्तचित्तः सुखमयि विचरम् सर्वचेष्टास्त्वदर्थम् त्वद्भक्तैः सेव्यमानानपि चरितचरानाश्रयन् पुण्यदेशान् दस्यौ विप्रे मृगादिष्वपि च सममतिर्मुच्यमानावमानस्पर्धासूयादिदोषः सततमखिलभूतेषु सम्पूजये त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्मैकात्म्यबोधे झटिति विकसति त्वन्मयोहं चरेयम् त्वद्धर्मस्यास्य तावत् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गमनोज्ञं तञ्चैनं भक्तियोगं द्रढयितुमयि मे साध्यमारोग्यमायुः दिष्ट्या तत्रापि सेव्यं तव चरणमहो भेषजा एव दुग्धम् मार्कण्डेयो हि पूर्वङ्गणकनिगतिदद्वादशाब्दायुरुच्चैः सेवित्वा वत्सरन् त्वां तव भट निवहैर्द्रावयामासमृत्युम् मार्कण्डेयश्चिरायुः स खलु पुनरपि त्वत्परः पुष्पभद्रातीरे निन्ये तपस्यन्नतुलसुकरतिः षट्तुमन्मन्तराणि देवेन्द्रः सप्तमस्तं सुरयुवतिमरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैर्नतु पुनरशकत्वज्जनं निर्जय प्रीत्या नारायणाख्यस्त्वमधनरसखः प्राप्तवानस्य पार्श्वं तुष्ट्यातोयमानः स तु विविधवरैर्लोभितो नानुमेने द्रष्टुं मायां त्वदीयां किल पुनरवृणोद्भक्तितृप्तान्तरात्मात्माया दुःखानभिज्ञस्तदपि मृगयते नूनमाश्चर्यहेतोः या ते त्वयि आशुवाता कुलजलदगलत्तो राशिमग्ने जगति स तु जले सम्भ्रमन् वर्षकोटिः दीनः प्रैक्षिष्टदूरे वटदलशयनं कञ्चिदाश्चर्यबालम् मेव श्यामलाङ्गं वदनसरसिजन्यस्तपादाङ्गुलीकं दृष्ट्वा त्वां कृष्टरोमा त्वरितमुपगतः मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह दृष्टवान् विष्टपौघम् भूयोऽपि श्वासवातैर्बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदाश्लेष्टुकामस्त्वयिपि हिततनौ स्वाश्रमे प्राग्वदासीत् गौर्या सार्धं तदग्रे पुरभिदथगतस्त्वत्प्रियप्रेक्षणार्थी सिद्धा दत्त्वा स्वयमयमजरामृत्युतादीङ्गतो भूत् एवं त्वत्सेवयैव स्मररि पुरपि सप्रीयते येन तस्मात् मूर्तित्रय्यात्मकस्त्वं ननु सकलनीयन्तेति सुव्यक्तमासीत् त्रिंशेऽस्मिन् सत्यलोके विधिहरिपुरभिन्मन्दिराण्यूर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वन्तु मायाविकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्भस्यपि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् श्री हरये नमः